श्रीरामं कौसल्येव श्रीरामं कौसल्येव यामुनीनां त्रातारं श्रीरामं कौसल्येव श्रीरामं कौसल्येव योगविद्योपदेशकं श्रीकृष्णं देवकीव श्रीकृष्णं देवकीव योगविद्योपदेशकं श्रीकृष्णं देवकीव श्रीकृष्णं कौमार ब्रह्मचारिणं देशिकं परशुधारिणं रेणुकेव परशुधारिणं रेणुकेव कौमार ब्रह्मचारिणं देशिकं परशुधारिणं रेणुकेव परशुधारिणं रेणुकेव भयप्रदं शाक्यमुनिं मायादेवीव शाक्यमुनिं मायादेवीव सर्वभूताभयप्रदं शाक्यमुनिं मायादेवीव शाक्यमुनिं मायादेवीव भक्तपापभारभृतं मनुष्यकुमारमेरीव मनुष्यकुमारमेरीव भक्तपापभारभृतं मनुष्यकुमारमेरीव मनुष्यकुमारमेरीव सर्वैरेतैर्गुणैर्विशिष्टं भगवन्तं भवन्तं सर्वैरेतैर्गुणैर्विशिष्टं भगवन्तं भवन्तं भगवन्तं भवन्तं भगवन्तं भवन्तम् लोकस्य हिताय अविद्या अंधकारापनोदनाय कुवादानां दूरीकरणाय सत्यस्य वेदनाय च सुषुवे तस्यै सुन्दरप्रियायै सौन्दर्याम्बायै नमः सौन्दर्याम्बायै नमः अधिष्ठानाय च मातृभूतेश्वराय भगवते नमस्तत् अधिष्ठानाय च मातृभूतेश्वराय भगवते नमस्तत् पूजकेभ्यश्च रमण भागवतेभ्यः नमस्तत् पूजकेभ्यश्च रमण भागवतेभ्यः नमस्तत् अधीशानाय च मातृभूतेश्वराय भगवते नमस्तत् पूजकेभ्यश्च रमण भागवतेभ्यः रमण भागवतेभ्यः रामा